यदाशक्ति क्षीरादिस्नानं समर्पयामि। ओम नमस्कारान् गृह्णातु। हरे ओम तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवीं स्वस्तिरस्वनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातभेजं तन्नोऽस्तु प्रपदे शञ्जदुष्पदिः। ओम शान्तिः शान्तिः शान्तिः। सहस्रशीर्षः पुरुषः सहस्राक्षसहस्रपात् स भूमिं विश्वतो वृत्वा अद्यतिष्ठद्दशाङ्गुलं पुरुषं देवेदगुं सर्वं यद्भूतं यत्सभव्यं तामृतत्वस्येषानः यदन्नेनाधिरोहति एतावानस्य महिमा अतोऽध्यायागुष्यपूरुषः बाधोऽस्य विश्वाभूतानि विपादस्यावृतुन्धिवि विपाधूत्थमुदयत्पुरुषः आधोऽस्येह भवात् पुनः ततो विष्णुं जग्रामतुः शासनानशनीयति तस्मात् विराडधायतः विराजोतिपूरुषः स चात्वत्यरित्यतः पत्यात् भूमिमधो पुरः यत्पुरुषेण अविशाः देवा यज्ञमनन्वतः वसन्तोऽस्यासीधाभ्यं भीष्म इद्मः शरत्कविः तास्यास्परिदयः त्रिसप्तः समिधः कृताः देवायत्यज्यन्तन्वानः अबद्धं पुरुषं वशुं तं यज्ञं वरिषिप्रोक्षन्नुः पुरुषं जातमग्रजः तेन देवाधयन्तः साध्या ऋषयच्छये तस्मात् यज्ञात् सर्ववतः ततः सामान्यजग्रे चन्दागुं सुजग्रे तस्मात् यथोस्तस्मादुधाजितः तस्मादस्वाधायन्तः एकेचोभयादतः गावोह जग्रे तस्माच्छादाधावयः यत्पुरुषं यदुः गदिदाव्यकल्पयन् मुखङ्किमस्य गौभाः गाभूरूपाधाक्षयते ब्राह्मणोऽस्य मुखमासि बाहुराजन्यकृतः पूरूदयद्धैष्यः अद्यागुं शूद्भुजायतः चन्द्रमामरसोजातः शुक्लोऽसोऽभ्युजायतः मुखादिन्दस्याग्निस्यः प्राणाद्भाजुधायतः नाभ्यादाशिदन्तरिक्षं श्रीशौभ्यो समवर्ततः पद्भ्यां भूमिर्विषस्तोत्रः तथा लोकारुन्नकल्पयन् वेदाहवेदं पुरुषं महन्तं आदित्यवर्णं तव सस्तुवाहे सर्वाणि रूपाणि चित्रधीरः नामानि कृत्वाभिवदत्यदास्ते आताभ्यजहारः शक्रप्रविद्वान् प्रतिशस्त्रस्तः त्वमेवं विद्वानमुदयमवधि नान्यपुन्ता अजनाय विद्यते यज्ञेन यज्ञमयनन्ददेवाः तानि धर्माणि प्रभान्यासन् देहनागं महिमानस्तुते पूर्वे साध्या सन्ति देवः अभ्यस्तं भूतप्रतिभैरसाक्षः विश्वकर्मणः समवर्तदाधि तस्य पृष्ठाद्भूतमेधि यत्पुरुषस्य विश्वमाधारमध्ये वेदाहवेदं पुरुषं महन्तं आदित्यवर्णं समसत्तात्मनेवानमुदः जहोति नान्यकृत्वा अजनाजविद्यते यज्ञेन यज्ञमयगन्धदेवा तान्यर्थान्यसन् देहनागं महिमानस्तुते यत्र पूर्वे साध्य सन्ति देवः अभ्यस्तं भूतप्रतिभैरसाक्षः विश्वकर्मणः समवर्तदाधि तस्य त्वष्टा विदधुध्रुवमेधि यत्पुरुषस्य विश्वमाधारं गोविन्दा गोविन्दा आदित्यवर्णं तव सत्परस्तात्त्वमेवं विद्धा नमोदयमवधि नान्यत्पुरुषाख्यते जनाय तथापतिक्षरति गर्भे अन्तः अजायमानो मुदाध्यायते तस्य धीरास्परिधानन्ति योनि मरीचीनां पदविच्छन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोषाय ब्राह्मणे सुब्राह्मण्यः देवाग्रेसप्रबन्धो यस्वैवं ब्राह्मणो विद्यात् तस्य देवासंसतिः ईश्वरे लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपं
अश्विनं व्याप्तं विश्वं महिषामः अहं महिषामः सर्वं महिषामः ओम गोविंद గోవింద గోవింద